सद्गुरुं तन्नमामि। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सकलोपचारार्थे सकल पूजा परिपूर्णार्थे गंधाक्षत पुष्पाणि समर्पयामि। अदधूपः ब्राह्मणोऽस्य मुखमासीर्बाहु राजन्यः कृतः ऊरुदस्य जतवैषः पदभ्यागुशूद्रो अजायत। धूपं ग्रापयामि। चंद्रमा मनसो जातचक्षुः सूरजो अजायत। श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत। दीपं दर्शयामि। सद्गुरु साईनाथ देवताभ्यो नमः। अथ नैवेद्यार्थे उपहार नैवेद्यं निवेदयामि। चतुरस्रमण्डलं कृतवान् तदुपरि नैवेद्यपात्रं निधाय गायत्री मन्त्रेण पात्रान् सम्प्रोक्ष धेनुमुदराम् अमृतीकृत्य ग्रासमुद्रया ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा ॐ अपानाय स्वाहा ॐ व्यानाय स्वाहा ॐ उदानाय स्वाहा ॐ समानाय स्वाहा ॐ ब्रह्मणे नमः। नैवेद्यं निवेदयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। करोद्वर्तनार्थे चन्दनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। शेषोपचारार्थे चरणकमले प्रार्थना पूर्वक नमस्कारं करोमि। तथा च मंगल आराध्य दीपं दर्शयामि। शिरडी माझे पंढरपूर साई बाबा रमावर बाबा रमावर साई बाबा रमावर शुद्ध भक्ती चंद्रभागा भाव पुंडलिक जागा पुंडलिक जागा भाव पुंडलिक जागा याहो याहो अवघे जन करू बाबा श्री वंदन साई श्री वंदन करू बाबा श्री वंदन गणो म्हणे बाबा साये धाव पाव माझे आये पाव माझे आये धाव पाव माझे आये। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। गणपतये नमः। ॐ श्री साईनाथाय नमः।